दारिद्र्यदहनशिवस्तोत्र विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनिशकग्लादराय कालान्तकाय भुजगादिपङ्ककङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुःखभवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चर्माम्बराय शवभस्मविलेपणाय फालेक्षणाय मणिकुण्डलमण्डिताय मञ्जिरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय गौरिविलासनाय महेश्वराय पञ्चाननाय शरणागतकल्पकाय शर्वाय सर्वजगतामधिपाय तस्मै दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालन्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्रदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गुणेश्वराय गीतप्रियाय ऋषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वदारिद्र्यनाशनं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनम् इति श्रीवसिष्ठकृतदारिद्र्यदवनस्तोत्रसम्पूर्णम्